ॐ नमो भगवते वासुदेवाय। द्वितीयस्कन्धः अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवम् एतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चकमामस्तु यजेद ब्रह्मस्पतिम् इन्द्रमिन्द्रियकामस्तु प्रजाकाम प्रजापतीन् देवी मायां तु श्रीकाम तेजस्कामो विभावसुं वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यकामस्त्वदिदं स्वर्गकामोदित्वान् देवान् राज्यकाम साध्यान् संसादगो विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकाम इळां यजेत् प्रतिष्ठा काम पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोत्पर उर्वशीम् आधिपत्यकाम सर्वेषां यजेद परमेष्टिनम् यज्ञं यज्ञेद्यस्काम कोशकाम प्रचेतसम् विद्याकामस्तु गिरिशम् दाभन्त्यार्ति उमासुत सतीम् धर्मार्थ उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकाम पुण्यजानान् नोजसा कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्वृतिं त्वविचरन् यजेत् कामकामो यजेत् सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वो मोक्षकाम उदारतिः तीव्रेण भक्तियोगेन यजेदः पुरुषं परम् एतावानेव यजताम् इह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतः सङ्गतः ज्ञानं यदा प्रतिनिवृत्तगुणोर्निचक्रम् आत्मप्रसाद उदयत्र गुणेष्वसङ्गः कैवल्यसम्मदपदस्त्वदभक्तियोगः को निर्वृतो हरिकथासुरधिं न कुर्यात् शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासः किमृशं कविम् एतच्छुश्रूषतां विद्वन् सूदनोर्हसि भाषितुं कदा हरिकथोर्दर्का सतां न्यूसदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकैक्रीडन् कृष्णक्रीडां य आददे वैयासकिश्च भगवान् वासुदेवः परायणः उरुगाय गुणोदारा सतां स्युर्हि समागमे आयुर्हरदि वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्थे यक्षणो नीत उत्तमश्लोकवार्तया तरवः किं न जीवन्ति भस्त्रा किं न श्वसन्त्युत न खादन्ति न मोहन् मेहन्ति किं ग्रामः पशवो परे श्वविटाहाराष्ट्रखरैः तुदः पुरुषः पशुः न यत्कर्णपथोपेतो जादु नाम गदाग्रजः बिले बदोरुक्रम विक्रमान्ये न शृण्वद कर्ण पुडे नरस्य जिह्वा सती दार्धुरिके वसूत न चोबगायत्युरुगाय गादाः भारपरं पट्टकिरीडजुष्टम् अप्युत्तमाङ्गं न मे मुकुन्दं शावौ करौ नो कुरुत सपर्यां हरेर्लसत्काञ्चन कङ्गणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्म भाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवन् शवो भागवताङ्क्रिरेणुं न जातुमर्त्योर्बिलवेदयस्तु श्रीविष्णुपद्यामनुजस्तुलस्या श्वसञ्जवो यस्तु न वेदगन्धम् तदश्मसारं हृदयं वदेदं यद्गुह्यमाणैर्हरिनामधेयैः न विक्रियेदाद यदा विकारो नेत्रे जलं गात्ररुहेषु हर्षः अधाभिदेह्यङ्ग मनोनुकुलं प्रभाषसे भागवत प्रधानः यदा कवय्यास किरात्मविद्या
विशारदो नृपतिं साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे तृतीयोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरु भगवन् नमस्ते।